श्रीमद्रामायणे बालकाण्डे प्रथमसर्गे षोडशः श्लोकः। किञ्चित् शीघ्रं गन्तुं प्रयतामहे अद्य। अनेकान् श्लोकान् पठामः। अस्तु, अत्र षोडशः श्लोकः अस्ति। आरभामहे अत्र। कमला भगिनी। सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैकप्रियदर्शनः। पदच्छेदनम् अन्वयार्थः वदतु भवती एव। सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमः च एव सदा एव प्रियदर्शनः। पदच्छेदः महोदय। पदविवरणं प्रतिपदम्। सर्वदा अभिगतः रामः सर्वदा अभिगतः सद्भिः समुद्रः इव रामः सर्वदा अभिगतः द्वितीयवाक्ये आर्यः सर्वस्वनः सदा एव प्रियदर्शनः। सः रामः सः आर्यः सर्वसमः रामः सदा एव प्रियदर्शनः सदा एव प्रियदर्शनः च सर्वं सर्वाणि रामस्य विवराणि दत्तवन्तः। आर्यः सर्वसमः प्रियदर्शनः सर्वाणि पदानि रामस्य विवराणि विशेषणगुणानि दत्तवन्तः महोदय। समीचीनं। रङ्गवान् महोदय, किं भवति? उत्सुकः? प्रयत्नं करोमि महोदय। सर्वदा अभिगतः सद्भिः समुद्रः इव सिन्धुभिः सर्वदा सदा अभिगतः अभिगत इत्युक्ते अप्रोच् उपगम्य अथवा उपस्थितिः षड्भिः सज्जनैः सह समुद्रः इव सिन्धुभिः सिन्धुभिः इत्युक्ते नदीः नदीभिः यथा नदीभिः नदीः समुद्रं प्रति गच्छति समुद्रं गन्तुम् इच्छति तदा रामः सर्वदा सज्जनाः समूहं अभिगतः उपगच्छत् उपस्थितिः उपगम्य भवति तत्र भवति क्रियापदं स्वीकरोत्। अन्यवाक्यम् आर्य सर्वसमश्चैव सदैक प्रियदर्शनः सः रामः आर्यः पण्डिताः ब्राह्मणाः मध्ये सर्वसमः यूनियन् कम्प्लीट् यूनियन् सर्वसम इत्युक्ते यूनियन् साधर्म्यः
वक्तुं शक्यते साधर्म्यः ऐडेण्टिटि साधर्म्यश्च एव सदैक सदा एव प्रियदर्शनः रामः सर्वदा आर्यसमूहे ब्राह्मणा पण्डिताः समूहे समूह मध्ये सर्वसमः योजितुम् एव सर्वदा प्रीत्या दृष्टः अस्ति इति तात्पर्यम् इति पदानि दृष्ट्वा इति किञ्चित् अर्थः अवगम्यते परन्तु वस्तुतः अर्थः कः सौम्या भगिनी नमस्ते महोदय नमस्ते Ilangovar Mahoday, what he said, like Nadi going towards Samudra, like that. I didn't understand if Rama is attracted, go towards good people or the good people go towards Rama. Kim vadati, Kamala Bhagini? सज्जनाः अहं चिन्तयामि यथा समुद्रः सिन्धुभिः आह्वानित तथा एव रामः सर्वदा अभिगतः He stays there and he accepts, just like a ocean accepts all the rivers coming to it, Rama accepts all the people that are coming to him and is present with them. So who is going towards whom? The river is going towards the ocean. And Rama? Rama, I think, is the one who... accepts everybody coming to him. So everybody is going towards Rama. Yeah, like an ocean which is reached by the river, so he can be reached, by those who have it can also be reached like that. महोदय किन्तु सद्भिः एव पदमस्ति महोदय इट् मीन्स् बै द सज्जनास् रैट् सो द सज्जनास् और् रामा इस् रामा इस् गोयिङ्ग् टुवर्ड् द सज्जनास् रैट् महोदय You said Sadbhi is by, right? By. By the right people. Approachable by the Sajjanas. Approached by Sajjanas. Rama is approached by Sajjanas. So Sarvada Abhigataha Sadbhihi Samudraha Iva Sindhavi. Atra Upama Alankara Kena Sahakaha Ramaha Ramasya Upama Kena Sahakrete नदीभिः समुद्रः अवगम्यते अभिगम्यते द्वयोः अपि सर्वदा अभिगतः अभिगमन अभि गोयिङ्ग् टुवर्ड्स् अभिगमन अप्रोच् गोयिङ्ग् टुवर्ड् अभिगमन अभि मोस्ट् आफ् द टैम्स् इण्डिकेट्स् टुवर्ड्स् रैट् अभिनमन अभिनमति अभिवदति एण्ड् अभिवादनम् अभिगमनम् आल् दिस् देन् आर्यः अग्रिमम् आर्यः सर्वसमः चैव सो आर्यः किम् अस्ति
Swaram. Panditaha, adava. Panditaha, brahmanaha, jnanihi. Kumari bhagini. Sajjana. So what is here? Who is Sajjana? Who is Sajjana? Yeah. Sajjana Hakahatra. Ariha api ekavachana asti, so Ariha Ramaha eva asti. Rama eva. Arya padasya moolam kim? Arya. Karya padasya moolam kim? Kridhatu maurya. Kridhatu. Tatha arya padasya dhatu kaha bhavati marrati? Ru dhatu. Ru. So ru samanyata means like a one, like a Ruju, Ruju, Rujati, that's also there. Ru usually means like a straight, noble. The Arya, who is noble, noble person. He behaves properly, that is Arya. Arya Sarva Samaha Chaiva Sadaika Sada Eka Priyadarshana. He treats everyone, all the noble people, equally. Is it that? No, no. Where is he himself is noble? There is not. He is not saying that he treats other noble people equally. Arya is he is Arya. Sorry. Arya is his adjective. Sarva samaha, yeah. All the people equally. I think. Yathat puram api agacchit sarva samaha. Equally means what? That is a big debate, right? Equally means what? Everybody. Sarvesham kalyanam karoti, sarvesham sarvebhya muktim dadati. Treats all equally. Katham equally. Ravanam katham equally. Ravanam, Lakshmanam, sarvesham ekava samanam. Kumbhakaranam, Sarpanakam. Vachanam eva maryada purva, maryada purushottama. Yeah, vachanam, sarva sama means, sama is, sama, yeah, that's just, you can just. I think everybody is treated equally, except the doshas which are there, that is not accepted. Yeah, that means everybody is not equal. People have doshas, but people, dosha yukta janaha, they are not equal. So all the people who are clean minded people. Which minded? Clean minded, I mean like with good intent. Sajjana. We'll treat all of them equally. Okay. Ek Ramaha Eva Eka Eva Priyadarshanah Tadardham Ramaha Dujjane Api Dujjane Priyam Pashyati. No, Sada Ek, this is a different word, right?
अन्यत्पूर्ण सदा एक प्रियदर्शन सदा सदा पदम जानी सर्वदा एक प्रियदर्शन इदानीं प्रश्न एक प्रियदर्शन से अर्थ एक प्रियदर्शन ऑलवेज डिलाइटफुल काउंटेनेंस डिलाइटफुल काउंटेनेंस एक प्रियदर्शन इदानीं एक प्रियदर्शन एक प्रियदर्शन अस्ती अर्थ अभी सहैव सर्वेषां एकैकः प्रियदर्शनः इत्युक्ते अतीव प्रियदर्शनः इति अन्ये जनाः अन्ये पुरुषाः यथा रामः अस्ति तथा प्रियदर्शनाः न सन्ति एकः एव प्रियदर्शनः अस्ति समूहे जनेषु लोके एकः एव प्रियदर्शनः सप्तदशः श्लोकः अग्रे सुरेश महोदय स च सर्वगुणोपेतः कौसल्या नन्दवर्धनः समुद्र इव गम्भीर्ये धैर्येण हिमवान् इव स च सर्वगुणोपेतः कौसल्य आनन्दवर्धनः समुद्र इव गम्भीर्ये धैर्येण हिमवान् इव यदा पदच्छेदनं भवति यत्र सन्धि अस्ति तस्य सन्धिच्छेदनमपि कर्तव्यम् यथा स च इत्युक्ते सः च इति अस्ति सः च सर्वगुणोपेतः इति एकं पदम् अनन्तरं कौसल्यानन्दवर्धन इति एकं पदम् समस्तपदमस्ति कौसल्यायाः आनन्दवर्धनः कौसल्यायाः आनन्दस्य वर्धनं करोति इति वर्धयति आनन्दवर्धनः सन्धिकार्यमपि पदच्छेदनमपि कर्तुम् अर्हितुं कुत्र कौसल्य आनन्दवर्धनः तत्तु पदच्छेदनं न भवति किमर्थं पदम् एकमेव अस्ति तत्र समस्तम् इदानीं सन्धि अभवत् समासपदे सन्धि अभवत् पदच्छेदनं करोतु इति यदा श्लोके पदच्छेदनं कर्तुं प्रभवामः तदा पदानि कानि इति आदौ ज्ञानं भवेत् किं भवति अभिज्ञानम् अभिज्ञानम् इत्युक्ते परिचयः पदपरिचयः अत्र सः इति एकं पदं च इति द्वितीयं सर्वगुणोपेतः इति एकं पदं तत्रापि सर्वगुण उपेतः इति तत्र समस्तपदे पदानि पदद्वयमस्ति समस्तपदे परन्तु पदच्छेदनसमये तथा एकं पदमेव वक्तव्यं सर्वगुणोपेतः इति एकं पदं परन्तु समस्तपदस्य विग्रहः करणीयः विग्रह मीन्स् दट् इस् अ समासविषयः विग्रह मीन्स् अगेन् ब्रेकिङ्ग् डौन् आफ् द समस्तपद बट् दट् इस् नाट् अ पदच्छेदनं दट् इस् अ विग्रहवाक्यम् इति वदन्ति विग्रहवाक्यं मीन्स् समस्तपद इस् देर् बट् वाट् इस् द मीनिङ्ग् आफ् द समस्तपद
that we'll have to, that we can explain in an alternate sentence. Yatha sarva guna upetaha ityukte kim tasya artham janimah vayam sarva guna sarva gunaihi upetaha iti sarva gunaihi upetaha upetaha ityukte sanyuktaha sarva gunaihi upetaha iti tasya vigraha vakyam bhavati tatparyam kim sarva gunaha asmin इत्युक्ते रामे सन्ति इति सर्वगुणोपेतः इति वक्तुं शक्यते. अनन्तरं तथैव कौसल्यानन्दवर्धने इति एकं पदम्. इदानीं तत्र अन्तःसन्धिः वर्तते. अन्तः तस्य अन्तः इत्युक्ते समस्तपदे अन्तः सन्धिः वर्तते, सन्धिः भवति, परन्तु पदं तु एकमेव. श्लोकस्य पदच्छेदनं करोतु इति यदा भवति तदा पदं तु एकमेव, कौसल्यानन्दवर्धन, कौसल्य आनन्दवर्धन इति न वक्तव्यं, पदं तु एकम्. इदानीम् अनन्तरं प्रत्येकं पदस्य विवरणसमये तस्य किञ्चित् छेदनं कृत्वा, छेदनम् इत्युक्ते तस्य पदानि कानि विद्यन्ते तस्मिन् समस्तपदे इति दृष्ट्वा तस्य विवरणरूपेण वाक्यम् एकं रचयितुं शक्यते. यथा कौसल्यानन्दवर्धनः इत्युक्ते कौसल्यायाः आनन्दवर्धनः इति प्रथमं सोपानम्. अनन्तरं पुनः आनन्दवर्धनः इत्युक्ते किं, कौसल्यायाः आनन्दं वर्धयति अथवा आनन्दस्य वर्धनः, आनन्दस्य वर्धनः इत्युक्ते किम्, आनन्दं वर्धयति इति, कौसल्यायाः आनन्दवर्धनः इति विवरणं क्रियताम्. अनन्तरं समुद्र तत्रापि पदच्छेदनं, पदच्छेदनकरणसमये समुद्रः इति वक्तव्यं. समुद्र इति पृथक् पदमस्ति, तत्र सन्धिः अस्ति, सन्धिः विसर्गलोपः. समुद्रः इव गाम्भीर्ये धैर्येण हिमवानिम इत्येव पदानि. समुद्रः इव, समुद्र इव सम्यक् भगिनि. तत्र हिमालय, हिमवान्, हिमाचल, हिमाचलः एव, हिमपर्वतः एव. तत्र कस्य कस्य केन सह उपमा विद्यते अत्र? समुद्रः एव गाम्भीर्ये, हिमवान् इव धैर्य, धैर्य गाम्भीर्यं, धैर्यं, हिमवान् धैर्यवान् अस्ति इति प्रसिद्धः. धीरः अस्ति इति प्रसिद्धः, धीरः हिमवान्. इस् वेरि स्टाण्डिङ्ग् दर् हिमवान् लैक् पेशण्ट्लि, पेशन्स्लि, धैर्येण. समुद्रः इव गाम्भीर्य, गम्भीरः अस्ति समुद्रः. किं गम्भीरः इत्युक्ते किम्, किं करोति सः? समुद्रः गम्भीरः अस्ति. It's profound, profound deep. Bruhat asti. Kim asti bhagini? Bruhat. Bruhat. Gambhiraha, profound kada bhavati, agadhaha, ityuktu bruhat agadhaha kada bhavati, tasya parinama kaha. Gambhira is a serious. Gambhira is a serious. Shanta. Serious. Shanta tata kimapi tasmin samudre, kimapi tatra kshapatu tasmin. Yada ekam shilakhandam, tatra parvatah api पतति चेत् तस्मिन् समुद्रे, समुद्रः तथैव भवति, तत् तत् चाञ्चल्यं न भवति,
सामान्यतः इति गंभीरः इमवानिमः समुद्रेव स्मृति भगिनी कः अस्ति जय महोदय द्रष्टव्यं समुद्रेव सन्धि अस्ति सूत्रं किं विसर्ग विसर्ग सन्धि सूत्रं विसर्ग सन्धि So this way then last week not last week it was 2 days back strength samudras eva antram samudrar eva समुद्रस्य वा which sutras you remember just randomly susajusho okay one but jnane sutrani kani sante can it be the kharas samudras It cannot be the Kharasanya Sarjanya, because that's... Where is? There is no Khara, there is no Avasana. Yeah, there's no Khara, yeah, that's what I'm saying, it's not that one, so... That is one sutra, okay. Then, what is the other one? Bho Bhago. Bho Bhago. So, would that be applicable here, Bho Bhago? लोपः शाकलस्य लोपः शाकलस्य प्रथमं लोपोदयस्य लोपः शाकलस्य ओके विष्णुना अष्टादशः तेलङ्गान महोदय विष्णुना सदृशो वीर्यः सोम सोमवत् प्रियदर्शनः कालागृह कालाग्निसदृश क्रोधे शमया पृथिवीसमः विष्णुना सदृशो वीर्ये सोमवत् प्रियदर्शनः कालाग्निसदृशः क्रोधे शमया पृथिवीसमः धननेन अष्ट इदानीं किम् अर्थः कः भवति अत्र विष्णुना सदृशः वीर्ये अर्थः विष्णुना वीरः Soma means might be Shankara, like a Priya Darshi. Soma Vat Priyadarshanah. Soma Vat Priyadarshanah. Soma Kaha? Chandra Eva. Chandra. Chandra. सोमवारः
कालाग्नि सदृश क्रोध है काली इतनी लाइक अग्नि विश टेक से वेरी बड़ी लाइक ए क्रोध और पृथ्वी बेयर से वेरी बड़ी ऑन हर एंड शी क्षमावान अग्नि सदृश अग्नि सामान्य अग्नि नास्ति कालाग्नि कालाग्नि कदा भवति प्रलय काले काला क्रोधे क्रोधे यदा क्रोध भवति तस्य यदा कालाग्नि सदृश भवति सः कालाग्नि प्रलयकालस्य प्रलयकालाग्नि प्रलयकाले अग्नि उद्भवति तत् सर्वं संहरति इति अनन्तरं क्षमया पृथ्वी समः क्षमया पृथ्वी समः पृथ्वी किं करोति अत्र श्लोकेषु अत्र इदानीम् उपमा विद्यते तत्तत् सर्वे गुणेषु कः कः प्रसिद्धः का प्रसिद्धा अत्युत्तमः कः इति अत्र अनन्त किमस्ति समुद्रे एव गाम्भीर्ये गाम्भीर्ये गम्भीरः गम्भीरतमः समुद्रः प्रसिद्धः लोके हिमवान् धैर्यवान् धीरः इति प्रसिद्धः धीरतमः अनन्तरं वीर्ये वीरतमः विष्णुः किमर्थं वीरतमः विष्णुः अवतारेण दुर्जनः हरति हरति अवतारेपि विष्णुमूलरूपेपि विष्णुरूपेपि राक्षसानां संहारं करोति सः सर्वदा इति तस्य तस्मात् कोऽपि अधिकः नास्ति वीर्ये इति अनन्तरं सोमात् प्रियदर्शनः चन्द्रः प्रियदर्शनः चन्द्रः शीतलः प्रियदर्शनः अनन्तरं कालाग्निक्रोधे कालाग्निसदृशः प्रलयाग्निः पृथिवी स्म पृथिवी क्षमायां धरित्री इति प्रसिद्धा त्यागे सः कुबेरः इव सत्ये धर्मस्य पालनं धर्म इव अपरः अपरः इत्युक्ते अन्यः धर्म इव अन्यः इत्युक्ते किं धर्मस्य प्रतिकृतिः इव सत्ये इत्युक्ते सत्यधर्माचरणे धर्मः कः धर्ममूर्तिः धर्मराजः कः धर्मराजः देवः कः धर्मदेवः यमधर्मः सत्ये प्रसिद्धः सत्यपालने कथं प्रसिद्धः सत्यपालने how is it known for सत्य वाट् इस् सत्य पापपुण्य
गणनीय गणना गणना सो सत्य ही नेवर deviates or makes any mistake. He is very strict on that. He has to follow that. Satya. Satya means that sincere or honest. Now here, dhanadena samastyage, samahatyage. So dhanadaha kaha? Kuberaha. Kuberaha. तेन समह त्यागे त्याग सौ इज कुबेर प्रसिद्ध फॉर त्याग यू कैन थिंक वी डोंट नीड टू नो द स्टोरी एंड द बैकग्राउंड बट ही डजंट एंजॉय हिमसेल्फ ही डजंट एंजॉय हिमसेल्फ धनदाह तस्य समीपे बहु धनम अस्ति परंतु अन्येभ्यः ददाति सो धर्म इज मेक स्वामी ओके ओके सुमित भगिनी द्वितीय तमेव गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं ज्येष्ठं न एतदेव द्वितीया पङ्क्ति यत् ओके ओके तमेव गुणसम्पन्नं रामं सत्यपराक्रमं सुलभमस्ति ओके अग्रे अग्रे अस्ति कुमारवेङ्कटमहोदय ज्येष्ठं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकां जया तो एतस्य अत्र पदच्छेदनं करोतु सन्धिच्छेदनं ज्येष्ठम् इति एकं पदम् ज्येष्ठं श्रेष्ठगुणैः युक्तं प्रियं दशरथः प्रकृतीनां हितैः युक्तं प्रकृति प्रिय काम्यया इदानीम् अर्थः कः भवति इदानीं नवदश श्लोकपर्यन्तं रामस्य गुणाः प्रकीर्तिताः संकीर्तिताः अनन्तरं इदानीं विंशतितमश्लोके किमुच्यते ज्येष्ठं श्रेष्ठगुणैः युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया इदानीं किञ्चित् रामस्य गुणाः उक्ताः पूर्वम् इदानीम् अग्रिमकथा आरभ्यते तत्र बालकाण्डे प्रथमसर्गः सम्पूर्णरामायणस्य संक्षेपः समासरूपेण विद्यते समास इत्युक्ते संक्षेपः समासरूपेण सम्पूर्णरामायणस्य समरि अस्ति बालकाण्डे शतश्लोकाः विद्यन्ते अस्मिन् सर्गे बालकाण्डेन भवतु बालकाण्डस्य प्रथमसर्गे तत्र नवदशश्लोकपर्यन्तं तस्य रामस्य अवतार पीठिका विद्यते प्रश्नोत्तररूपेण इदानीम् अग्रे कथा सरति अग्रे किं
ज्येष्ठं श्रेष्ठगुणैर्दत्तम् अत्र प्रथमाविभक्तिपदं किम् अस्ति पुनः ज्येष्ठं श्रेष्ठगुणैः युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैः युक्तं प्रकृतिप्रियकाम्येय अत्र अग्रिमम् अत्र अग्रिमम् अत्र वाक्यमपि पठतु चरणमत्र यौवराज्येन संयोक्तुमै इदानीं एते त्रीणि वाक्यानि अथवा तिस्रः पङ्क्तयः विद्यन्ते अत्र तत्र सर्वं सर्वाः मिलित्वा किं भवति इति पश्यन्तु सौम्या भगिनी प्रथमं किमस्ति अत्र प्रथमाविभक्ति पदं दशरथः महोदय अनन्तरं श्रेष्ठगुणे दशरथः सुतं हितैः प्रकृतिप्रिया यौवराजयेन महीपतिः महोदय महीपतिः अनन्तरं क्रियापदम् ऐच्छत् अस्य अर्थः कः इच्छति इच्छति और ददाति यच्छति न भगिनि यच्छति न ऐच्छति ऐच्छत् इष् धातुः लङ् लङ् इच्छति भूतकाले भूतकाले लङ्लख ऐच्छत् भूतकाले स इत्युक्ते इच्छाम् अकरोत् इति इच्छाम् अकरोत् कः अकरोत् इच्छाम् रामः युवराज न कः अकरोत् इच्छाम् दशरथः महीपतिः दशरथः ऐच्छत् किम् ऐच्छत् रामः युवराज इदानीं पदं किम् अस्ति अत्र यौवराज्येन यौवराज्येन संयोक्तुम् ऐच्छत् अत्र यौवराज्येन इत्युक्ते युवराज प्रातिपदिकं किम् अत्र यौवराज्येन युवराज्यः प्रातिपदिकं युवराज्य यौवराज्यं यौवराज्यं तृतीया विभक्ति यौवराज्येन यौवराज्यम् इत्युक्ते युवराज्यस्य भावः यौवराज्यम् युवराज्यम् इत्युक्ते किं युवराज्यं पदवी अस्ति युवराज्यं पदवी अग्रिमराजा कः भवति इति पदवी अस्ति स्वस्थानं प्रपोज़ किंग प्रिंस तृतीया विभक्ति महोदय ऐ डिडंट अंडरस्टैंड यौवराज्येन हाउ इज इट तृतीया यौवराज्य पदवीं संयोक्तुम् ऐच्छत् युवराज पदव्या संयोक्तुम् ऐच्छत् इति युवराज युवराज स्थानेन स
संयोक्तम् तत् युवराजस्थानं यौवराज्यम् इत्युच्यते अत्र. यौवराज्यं तेन पदेन संयोक्तुम् ऐच्छत् संयोक्तुं योजनं कर्तुम् अथवा नियुक्तम् पट्टाभिषेकं क्रौन् प्रिन्स् संयोक्तुम् ऐच्छत् प्रीत्या तु सर्व प्रीत्या प्रीतिभावेन इति प्रीत्या. अनन्तरं कानि पदानि सन्ति ज्येष्ठं ज्येष्ठं कः रामः रामः ज्येष्ठपुत्रम् अनन्तरं कीदृशं रामं श्रेष्ठगुणैर्युक्तं श्रेष्ठगुणैः युक्तं सर्वे गुणाः पूर्वं प्रोक्ताः सन्ति तादृशगुणैः युक्तं प्रियं प्रिया अपि अस्ति दशरथः सुतम् पुनः द्वितीयं द्वितीया पङ्क्तिः का अत्र प्रकृतीनामितयुक्तं प्रकृतिप्रेकाम्या तत् प्रकृतिः इत्युक्ते प्रकृतिः प्रजाः प्रजाः प्रकृतिः प्रजा इति प्रकृतीनां प्रजानां हितैः युक्तम् अनन्तरं प्रजाप्रियकाम्यया इति तदा सुलभं भवति. Whether prakriti will include all animal kingdom? Yes, everybody. Yes, that's right. Praja. Prakriti praja priyakamaya means whatever in this kingdom, everything. Prakriti priyakamaya prajaya the prajajananam prajanam priyakamaya priyam कर्तुम् इच्छन् सः प्रकृतीनां हितैः युक्तम् अत्र प्रजानां हितैः युक्तम् इत्युक्ते प्रजानां हितैः युक्तं किं युक्तम् महोदय प्रकृति इत्युक्ते प्रजानाम् एव वा सर्वभूतानि सर्वभूतानि यथा लक्ष्मीकान्तमहोदयेन उक्तम् सर्वाणि भूतानि प्रकृतीनां हितैः युक्तं प्रियं ज्येष्ठं श्रेष्ठगुणैः युक्तमपि अस्ति प्रियमपि अस्ति प्रकृतीनां प्रजानां कृते हितैः युक्तमपि अस्ति तादृशं रामं यौवराजेन संयुक्तम् ऐच्छत् महीपतिः. समापयामः अत्र तस्याभिषेकस्य गोयिङ्ग् टु रीड् दिस् एनिबडि वाज़् नाट् रेड् तस्याभिषेकसम्भारां दृष्ट्वा भार्याथ कैकयी तस्याभिषेकसम्भारां दृष्ट्वा भार्याथ कैकेयी तस्य अभिषेकसम्भारां दृष्ट्वा भार्या अथ कैकेयी इति अत्र कथा. दशरथस्य भार्या कैकेयी रावणस्य अभिषेकसम्भारान् दृष्ट्वा अभिषेकसम्भारान् सम्भारान् तस्य अर्थः सम्भारान् बहुवचनमस्ति
अभिषेकार्थं कार्याणि कार्याणि न पदार्थं पदार्थान् वस्तूनि तस्य अभिषेकवस्तूनि सिद्धानि अभिषेकसम्भाराणि सम्मितं दृष्ट्वा भार्या अथ कैकेयी भार्या कैकेयी अथ इत्युक्ते अनन्तरम् एवम् अग्रिमं पठतु तत्र पूर्वं तत्र वरा देवी वरणेन मया यच्छत पूर्वं दत्तवरा देवी वरमेन मया यच्छत वरम एनम अयाचत वरम एनम अयाचत पूर्वं तत्तु जानीमः पूर्वं पूर्वसमये दत्तवरा दत्तवरा किं भवति पूर्वम् एकं वरं प्राप्तवती पूर्वम् एकं वरं प्राप्तवती इत्युक्ते प्राप्तवरा इदानीं कथं भवति प्राप्तवरा दत्तवरा समानं किम् कमला भगिनी आं महोदय न समानं न महोदय दत्त गिवन् बै सम्बडी प्राप्त सेल्फ दत्तवरं दत्तवान् कैकेयी प्राप्तवती इति लब्धं लब्धं समानं महोदय लब्धं प्राप्तं लब्धं लब्धं दत्तं दशरथेन वरः दत्तः यस्मै सा अथवा यस्यै सा दशरथेन वरं वरः दत्तः इति दिस् इस् अ स्पेशल् kind of usage, right? Dattavara. Instead of Praptavara. Datta means somebody is giving her, but she becomes Dattavara. Means to whom it is given. Dattavara. Devi varam enam ayachata. Varam enam apuchata ayachata prarthayata. Kim prarthayata? Antimam vakyam dayamodaya. निवासनं च रामस्य भरतस्याभिषेचनम् What does it mean, लक्ष्मीकांत महोदय रामस्य आसनम् should be should not be given in place of that भरतस्य अभिषेक कर्तुम् किं भवति भरतस्य अभिषेचनम् इति सुस्पष्टमस्ति भरतस्य अभिषेचनम् अभिषेकः भवतु इति अनन्तरं रामस्य किं भवतु विवासन अभिषेक रामस्य अभिषेक राम शुड् बि कुमारी भगिनि अत्र वनवास नास्ति केवलं विवासनम् मीन्स् नाट् थ्रोन् It is going to be made a Yuvaraja, which is like a crown prince. So he should not be crowned. Deprived of his Yuvarajya Padam.
Vivasa in his place. In Rama's place. That is the general meaning that what Lakshmikanth Mohode is saying. Yeah. Vivasanam Asya Arthaha Vasanam Janima Vasana. Vasanam Na. Rajyat Gamanam Mohode. Nishkasanam Mohode. Nishkasanam. Banishment. Exile. Mahodaya. Exile. Bahishkaranam. Vivasanam. Vasanam kim bhavati? Vastra. Living. Vastra is a different meaning, but vasanam. Vasanam is living. To dwell, to live, to... Live. Vasaha iti. Vasanam. Vi vasanam kim bhavati? Vi tasya viruddha padam. Vivasanam means, suppose I am staying, dwelling at some, what is that sound? Is it somebody else's sound or my sound? Okay, so vasanam is some, is dwelling. Vivasanam is take, tasya vasanat nirgamanam, nishkasanam. So if I am going away, vivasanam karomi. So, now atra vivasanam asti, vasti. It is like a nijantam, prayanarthakata nijantam asti, vasanam. So vasanam is dwelling, vasanam is some, you are making somebody to dwell or live there, and vivasanam is you are making that person to go. So it's throwing him out. So I am vivasanam cha ramasya. So ramasya vivasanam bhavet. Na kevalam vayam gacchati chet vivasanam. Danim devi kai kai kim yachate tatcha vivasanam. Throw him out. Send him to vanavasa. Send him to. He is not asking vanavasa. Maybe next. Maybe asking. He is just saying throw him out. Vivasam. Astu. Sri Mama. Namaskaram. Dhanyavada Mahoday.